सौराष्ट्रदेशे विशदेति रम्ये ज्योतिर्मयम् चन्द्रकलावतंसम् भक्तिप्रदानाय कृपावतीर्णम् तम् सोमनाथम् शरणम् प्रपद्ये तम् सोमनाथम् शरणम् प्रपद्ये श्रीशैलसङ्गे विबुधातिसङ्गे तुलाद्रितुङ्गेऽपि मुदा वसन्तम् तमर्जुनम् मल्लिका पूर्वमेकम् नमामि संसार समुद्रसेतुम् नमामि संसार समुद्रसेतुम् अवन्तिकायाम् विहितावतारम् मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्योः परिरक्षणार्थम् वन्दे महाकाल महासुरेशम् वन्दे महाकाल महासुरेशम् कावेरिका नर्मदयोः पवित्रे समागमे सज्जनतारणाय सदैव मान्धाद्रिपुरे वसन्तम् ओङ्कारमीशम् शिवमेकमीडे ओङ्कारमीशम् शिवमेकमीडे पूर्वोत्तरे प्रज्वलिकानिधाने सदा वसन्तम् गिरिजासमेतम् सुरासुराराधित पादपद्मम् श्रीवैद्यनाथम् तमहम् नमामि श्रीवैद्यनाथम् तमहम् नमामि याम्ये सदङ्गे नगरेति रम्ये विभूषिताङ्गम् विविधैश्च भोगैः सद्भक्तिमुक्तिप्रदम् ईशमेकम् श्रीनागनाथम् शरणम् प्रपद्ये श्रीनागनाथम् शरणम् प्रपद्ये महाद्रिपार्श्वे च तटे रमन्तम् सम्पूज्यमानम् सततम् मुनीन्द्रैः सुरासुरैर्यक्ष महोरगाद्यैः केदारमीशम् शिवमेकमीडे केदारमीशम् शिवमेकमीडे सख्याद्रिशीर्षे विमले वसन्तम् गोदावरीतीरपवित्रदेशे यद्दर्शनात् पातकम् आशुनाशम् प्रयाति तम् त्र्यम्बकम् ईशमीडे प्रयाति तम् त्र्यम्बकम् ईशमीडे सुताम्रपर्णी जलराशियोगे निबध्य सेतुम् विशिखैरसङ्ख्यै श्रीरामचन्द्रेण समर्पितम् तम् रामेश्वराख्यम् नियतम् नमामि रामेश्वराख्यम् नियतम् नमामि यम् दाकिनी शाकिनिका समाजैः निषेव्यमानम् पिशिताशनैश्च सदैव भीमादि पदप्रसिद्धम् तम् शङ्करम् भक्तहितम् नमामि तम् शङ्करम् भक्तहितम् नमामि सानन्दमानन्दवने वसन्तम् आनन्दकन्दम् हतपापबृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथम् शरणम् प्रपद्ये इडापुरे रम्य विशालकेऽस्मिन् समुल्लसन्तम् च जगद्वरेण्यम् वन्दे महोदारतरस्वभावम् कृष्णेश्वराख्यम् शरणम् प्रपद्ये ज्योतिर्मय द्वादशलिङ्गकानाम् शिवात्मनाम् प्रोक्तमिदम् क्रमेण स्तोत्रम् पठित्वा मनुज्योतिभक्त्या फलम् तदालोक्य निजम् भजेच्च फलम् तदालोक्य निजम् भजेच्च।